ॐ श्रौत्रार्हन्ति चणैर्मुन्नैर्महर्षिभिरहर्दिवन्तो स्तूयमानोऽप्यगुणो विभर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र क्रियादिप्रकरणं पठन्तः स्मः। तिङन्ते क्रियादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र सर्वादौ डुक्रीयकरणे इति धातोः पठनं कृतं। द्रव्यविनिमयार्थे अयं धातुः भवति। ततः एतद्गणस्य विकरणव्यवस्था पठिता। क्रियादिभ्यः श्ना इति। तत्र क्रीणाति, क्रीणीतः इत्यादीनि रूपाणि साधितानि। ईहल्यगुहोः इति पूर्वं पठिता व्यवस्था, ईत्वव्यवस्था अपि स्मृता। अन्यानि अपि रूपाणि अस्य धातोः परस्मैपदपक्षे आत्मनेपदपक्षे च साधितानि। ततः प्रीयतर्पणे कान्तौ च श्रीयपाके मीयहिंसायां श्रीयबन्धने स्कुञ् आप्रवणे इति एते धातवः तत्र अस्माभिः पठिताः। तत्र स्कुञ् इति धातोः रूपाणि तु पठितानि, परन्तु अत्र पाक्षिकं श्नुप्रत्ययं कर्तुं यत् सूत्रमुक्तं तत् सूत्रमपि अस्माभिः पठितं, पठ्यमानं च वर्तते। स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुस्कुञ्भ्यश्च स्कुम्भ्यश्नुश्च इति। तत्र सौत्राणां धातूनां विषये अपि अत्र उच्यमानं वर्तते। तत्रापि स्तम्भु इति भवति। स्तम्भ इति धातोः रूपाणां सामान्यतया अस्माभिः तत्र व्यवस्था दृष्टा। तत्र मध्यमपुरुषे काचित् लोटि मध्यमपुरुषे काचित् विशिष्टा व्यवस्था अग्रे वक्ष्यते। ग्रन्थकारः युगपत् तत्र स्तम्भु स्तुम्भु इति धातुद्वयस्य विषये आदौ कथयन् अस्ति खलु। तद् अस्माभिः इदानीं द्रष्टव्यं भविष्यति। गतपर्याये लोटि मध्यमपुरुषे तत्र कश्चन दोषः मया आचरितः अभूत्, सः अपि अधुना परिष्कृतः भविष्यति। तत्र अस्माभिः स्तभान इति रूपं निर्मास्यते पक्षे, नाम श्नः पक्षे। अस्तु, तद् अग्रे साधनीयम् अस्ति। वयं पुनरपि नाम एकवारं सर्वाणि अपि रूपाणि पुनः अपि वदिष्यामः दार्ढ्यार्थं, विषयदार्ढ्यार्थं भवतु नाम। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र सौत्राः इति नोपधा इत्यपि ज्ञेयं, नलोप इति अनिदिताम् इत्यनेन इति शेषः, विष्टभ्नोति इति स्तम्भेः इति षत्वम्, अवष्टभ्नोति इति अवाच्चालम्बनाविदूर्ययोः इति षत्वम्, अवतष्टम्भेति स्थादिष्वाभ्यासेन इति षत्वम्, व्यष्टभतिति प्राक्सितादव्यवायेपि इति षत्वम्।
इति व्याख्यायाम् एतावत् पर्यन्तः च भागः अस्माभिः पठितः। तत्र वि उपसर्गपूर्वकतया मूले विष्टम्भीत् इति विष्टभत् विष्टम्भीत् इति विकल्पेन अङ् भवति, जुरुस्तम्भु इत्यादिना इति तत्र उक्तं। भवतु। स्तम्भु स्तुन्भु, स्तुन्भु इत्यपि धातुः वर्तते। तद्विषये अपि अग्रे पठनीयं वर्तते। अस्तु, एतावान् विषयः गतपाठे प्रवृत्तः। गतः पाठः अस्माकं क्रमे प्रथमः पाठः आसीत्। अधुना तावत् अस्माकं क्रमे तत्र क्रियादिप्रकरणस्यास्य द्वितीयः पाठः आरब्धो भवति। आम्, तत्र द्वितीये अस्मिन् पाठे किं कथयति मूले तद्द्रष्टव्यम्। आम्, स्तब्नोति, स्तुभ्नाति इति, नाम एषः स्तुन्भूयः द्वितीयः सौत्रः धातुः अस्ति खलु, तद्विषये कथयन्नस्ति। अस्तु, पश्यामः। आम्, तत्र श्नु भवति, पक्षे श्ना अपि भवति। श्नोः पक्षे रूपाणि वदामः। परस्मैपदिनः एव एते सौत्राः इति अस्माभिः गतपाठे ज्ञातमपि। अस्तु, स्तुभ्नोति, स्तुभ्नुतः, स्तुभ्नुवन्ति, स्तुभ्नोषि, स्तुभ्नुथः, स्तुभ्नुथ, स्तुभ्नोमि, स्तुभ्नुवः, स्तुभ्नुमः इति इमानि रूपाणि लटि भवन्ति। श्नोः पक्षे, श्नः पक्षे स्तुभ्नाति, स्तुभ्नीतः, स्तुभ्नन्ति, स्तुभ्नासि, स्तुभ्नीथः, स्तुभ्नीथ, स्तुभ्नामि, स्तुभ्नीवः, स्तुभ्नीमः इति इमानि च रूपाणि तत्र भवन्ति। सम्यक्। अधुना अत्र षत्वविषये किञ्चित् कथयन्नस्ति विशेषं ग्रन्थकारः। तं विशेषम् अपि अधुना वयं पश्यामः। तत्र सूत्रं वर्तते, वेस्कभ्नातेर्नित्यम् इत्यस्ति। तत्र वेः इति पञ्चमी विभक्तेः एकवचनं भवति खलु। स्कभ्नातेः इति च षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। नित्यं, नित्यम् इति तदेव क्रियाविशेषणत्वेन द्वितीयान्ततां भजते। क्रियाविशेषणानां कर्मत्वं कर्मत्वात् द्वितीया तत्र आयाति। अस्तु, व्याख्यात्रा तु इदं सूत्रं न स्पृष्टम्, अस्माभिरेव अस्य अर्थादिकं द्रष्टव्यम्। प्रकृते किं किम् अनुवर्तते इत्यपि विचारणीयं भवति। अपदान्तस्य मूर्धन्यः इति अधिकारः तु अस्ति एव। सहेः साढस्सः इत्यतः सः इति च अनुवर्तते। सूत्रार्थं पश्यामः। वेः परस्य स्कभ्नातेः सस्य शः स्यात्, नाम वि इत्येतस्मात् परतः यदि तदेव स्कन्भु इति धातुः वर्तते तर्हि तस्य सकारस्य षकारः भवति। एवं खलु। विष्कभ्नोति, विष्कभ्नाति, नाम श्नोः पक्षे विष्कभ्नोति, श्नः पक्षे विष्कभ्नाति इति च रूपं भवति। एवं किल। एवं वर्तते। अपि च स्कुभ्नोति इति अग्रे रूपं दत्तं खलु। इदं रूपं
तत्र सौत्रस्येव धातोः वर्तते। पश्यन्तु भवन्तः, अस्माभिः लटि स्तुन्भु इत्यस्य रूपाणि दृष्टानि। इदानीं स्कुम्भु इति वर्तते। स्कुम्भु इत्येतस्य रूपं दत्तं वर्तते। स्कुभ्नोति, स्कुभ्नाति इति। न लोपः अत्रापि अवगन्तव्यः। सम्यक्। स्कुभ्नोति इति श्नः पक्षे, स्कुभ्नाति इति श्नोः पक्षे, स्कुभ्नाति इति श्नः पक्षे। तत्र स्तुभ्नोति, स्तुभ्नुतः, स्तुभ्नुवन्ति, स्तुभ्नोषि, स्तुभ्नुथः, स्तुभ्नुथ, स्तुभ्नोमि, स्तुभ्नुवः, स्तुभ्नुमः इति एतानि रूपाणि तत्र परस्मैपदपक्षे भवन्ति। आत्मनेपदपक्षे स्तुभ्नाति, स्तुभ्नीतः, स्तुभ्नन्ति, स्तुभ्नासि, स्तुभ्नीथः, स्तुभ्नीथ, स्तुभ्नामि, स्तुभ्नीवः, स्तुभ्नीमः। सम्यक्। इति लटि इमानि रूपाणि भवन्ति। ततः लिटि रूपाणि, अस्तु, लिटि सर्वेषामपि धातूनां रूपाणि अग्रे वदामः, परन्तु नैव स्कुभ्नोति इति अस्ति खलु, मया शुद्धानि उक्तानि रूपाणि। ततः अपि पूर्वं वस्तुतः मूले स्कन्भु इति धातुः वर्तते खलु, तस्य रूपाणि आदौ वक्तव्यानि। एषः तु स्कुन्भु इत्यस्य धातोः रूपाणि वदन् अस्ति। कः? व्याख्याता। विष्कभ्नोति इति स्कन्भु इत्यस्य रूपाणि भवन्ति। ओहो, उक्तानि नोक्तानि इति नास्ति। स्कन्भु इत्यस्य षत्वयुक्तः विशेषः उक्तः। स्कभ्नातेर्नित्यं। सम्यक्। तर्हि स्कन्भु इत्यस्यापि उक्तानि सौत्रस्य स्कुन्भु इत्यस्य सन्ति इमानि रूपाणि। कानि? स्कुभ्नोति, स्कुभ्नाति इति। अस्तु, पुनः वदामि। श्नोः पक्षे स्कुभ्नोति, स्कुभ्नुतः, स्कुभ्नुवन्ति, स्कुभ्नोषि, स्कुभ्नुथः, स्कुभ्नुथ, स्कुभ्नोमि, स्कुभ्नुवः, स्कुभ्नुमः। श्नः पक्षे स्कुभ्नाति, स्कुभ्नीतः, स्कुभ्नन्ति, स्कुभ्नासि, स्कुभ्नीथः, स्कुभ्नीथ, स्कुभ्नामि, स्कुभ्नीवः, स्कुभ्नीमः इति लटि इमानि रूपाणि भवन्ति। सम्यक्। अस्तु, अग्रे पश्यामः। यान् विशेषान् एतान् सौत्राणां धातूनां सन्दर्भे कथयन् अस्ति व्याख्याता, तान् विशेषान् पठित्वा एकवारं सर्वस्यापि धातोः पुनः रूपाणि वदिष्यामः। अस्तु, नाम लटारभ्य लिङ्गं यावत्। अस्तु, इदानीम् अग्रे लोटि मध्यमपुरुषस्य एकवचने कश्चन विशेषः उच्यमानः वर्तते। सूत्रं तु अस्माकं श्रुतपूर्वं वर्तते। तत्र स्त्रीलिङ्गप्रत्ययप्रकरणे वा अथवा अन्यत्र वा वक्ष्यमाणा इत्यादिरूपसाधनवेलायां वा एतस्य श्नः षित्वञ्च तत्र ज्ञापकत्वेन स्वीक्रियते स्म, लिङ्गत्वेन स्वीक्रियते स्म। अतः परन्तु नाम अस्य पठनं लक्ष्यसिद्ध्यर्थम् अस्य सूत्रस्य पठनं तु अधुना एव अस्माभिः क्रियमाणं वर्तते। अस्तु, सूत्रम् एवं भवति। हलश्नश्शानद्धौ इति। हलः इति पञ्चम्यन्तं भवति, श्नः इति षष्ठ्यन्तं भवति, शानच इति प्रथमान्तं भवति, हौ इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति, हौ। आम्, प्रकृतसूत्रं प्रति विशेषेण किमपि अनुवर्तते इति नास्ति, सूत्रार्थं पश्यामः। हलः परस्य श्नः शानजादेशः स्याद्धौ परे। खलु, हलः परस्य श्नः श्ना इति प्रत्ययस्य स्थाने शानच् इति आदेशः भवति, हौ परे इति विशेषः अस्ति अत्रत्यः। अतः सर्वस्यापि सौत्रधातोः
लोटि मध्यमपुरुषे एकवचने सर्वं नाम क्रमशः विशेषं कथयन् अस्ति। स्तन्भु इत्यस्य कथयति स्तभान, शान च आदेशः जातः खलु। स्तुन्भु इत्यस्य कथयति स्तुभान, स्कन्भु इत्यस्य कथयति स्कभान, स्कुन्भु इत्यस्य कथयति स्कुभान। स्कुञ् धातुस्तु आप्रवणार्थकः, सः तु पूर्वं पठितः एव, परन्तु एतेषां चतुर्णां सौत्राणां विषये एवं वर्तते। कथयति पक्षे स्तुभ्नुहि इत्यादि इत्यादीनि पक्षे रूपाणि भवन्ति इति भावः। समीचीनं। तर्हि अयं कश्चन लोटिविशेषः हलश्नशानद्धौ यः मया ह्यः न दृष्टः, अतः स्कन्भु इत्यस्य धातोः लोटि एकवचने कश्चन दोषः आचरितः अभूत्, सः अधुना परिष्करणीयः वर्तते। अस्तु, स्तभान इति भविष्यति रूपम्। इदं स्तन्भु इति धातोः विषये परिष्करणीयम्। अन्येषु लकारेषु लकारेषु तु तस्य धातोः रूपाणि अस्माभिः उक्तानि एव वर्तन्ते। स्तन्भु स्तुन्भु, स्तुन्भु धातोः रूपाणि वदामः। सर्वस्यापि धातोः लटि तु रूपाणि उक्तानि एव सन्ति, अन्येषु लकारेषु अपि रूपाणि वदामः। स्तुन्भु इत्येतस्य लिटि रूपाणि वदामः। तुस्तुम्भ, तुस्तुम्भतुः, तुस्तुम्भुः, तुस्तुम्भितः, तुस्तुम्भथुः, तुस्तुम्भ, तुस्तुम्भ, तुस्तुम्भिव, तुस्तुम्भिमा। सम्यक्। लुटि स्तुम्धा, स्तुम्धा, स्तुम्धारौ, स्तुम्धारः, स्तुम्बधासि, स्तुम्बधास्थः, स्तुम्बधास्थ, स्तुम्बधास्मि, स्तुम्बधास्वः, स्तुम्बधास्मः। लृटि स्तुम्प्स्यति, स्तुम्प्स्यतः, स्तुम्प्स्यन्ति, स्तुम्प्स्यसि, स्तुम्प्स्यथः, स्तुम्प्स्यथ, स्तुम्प्स्यामि, स्तुम्प्स्यावः, स्तुम्प्स्यामः। लोटि श्नोः पक्षे स्तुभ्नोतु, स्तुभ्नुतात्, नैव स्तुभ्नोतु, स्तुभ्नुतात्, सम्यक्। स्तुभ्नोतु, स्तुभ्नुतात्, स्तुभ्नुतां, स्तुभ्नुवन्तु, स्तुभ्नुहि, स्तुभ्नुतात्, स्तुभ्नुतं, स्तुभ्नुत, स्तुभ्नवानि, स्तुभ्नुवाव, स्तुभ्नुवाम। समीचीनं। ततः श्नः पक्षे प्रथमपुरुषे स्तुभ्नातु, स्तुभ्नीतात्, स्तुभ्नीतां, स्तुभ्नन्तु। मध्यमपुरुषस्य एकवचने हलश्शानद्धौ इति स्मर्तव्यम्, अतः स्तुभान इति रूपं भविष्यति। स्तुभान, स्तुभ्नीतात्, स्तुभ्नीतं, स्तुभ्नीत। उत्तमपुरुषे स्तुभानि, स्तुभ्नानि, स्तुभ्नाव, स्तुभ्नाम। नैव स्तुभ्नानि, स्तुभ्नवाव, स्तुभ्नवाम इति श्नः पक्षे। सम्यक्। इदानीं लङ्लकारः श्नोः पक्षे आदौ वदामः। अस्तुभ्नोत्, अस्तुभ्नुताम्, अस्तुभ्नुवन्, अस्तुभ्नोः, अस्तुभ्नुतम्, अस्तुभ्नुत, अस्तुभ्नवम्, अस्तुभ्नुव, अस्तुभ्नुम। श्नः पक्षे अस्तुभ्नात्, अस्तुभ्नीताम्, अस्तुभ्नन्, अस्तुभ्नाः, अस्तुभ्नीतम्, अस्तुभ्नीता, अस्तुभ्नाम्, अस्तुभ्नीव, अस्तुभ्नीम इति लङि रूपाणि भवन्ति। विधिलिङि स्तुभ्नुयात्, स्तुभ्नुयातां, स्तुभ्नुयुः, स्तुभ्नुयाः, स्तुभ्नुयातं, स्तुभ्नुयात, स्तुभ्नुयां, स्तुभ्नुयाव, स्तुभ्नुयाम। श्नः पक्षे स्तुभ्नीयात्, स्तुभ्नीयातां, स्तुभ्नीयुः, स्तुभ्नीयाः, स्तुभ्नीयातं, स्तुभ्नीयात, स्तुभ्नीयां, स्तुभ्नीयाव, स्तुभ्नीयाम। इमानि रूपाणि भवन्ति। आशीर्लिङि स्तुभ्यात्, स्तुभ्यास्तां, स्तुभ्यासुः, स्तुभ्याः, स्तुभ्यास्तं, स्तुभ्यास्त, स्तुभ्यासं, स्तुभ्यास्व, स्तुभ्यास्म। लुङि अस्तौंप्सीत्, अस्तौंब्धाम्, अस्तौंप्सुः, अस्तौंप्सीः, अस्तौंब्धम्, अस्तौंब्ध, अस्तौंप्सम्, अस्तौंप्स्व, अस्तौंप्स्म। लृङि अस्तुंप्स्यत्, अस्तुंप्स्यताम्, अस्तुंप्स्यन्, अस्तुंप्स्यः, अस्तुंप्स्यतम्, अस्तुंप्स्यत,
अस्तुं स्यम्, अस्तुं स्याव, अस्तुं स्याम इति इमानि रूपाणि भवन्ति। ततः लटि स्कन्भु इति धातोः रूपाणि, एवं खलु। स्तन्भु, स्तुन्भु, स्कन्भु, स्कुन्भु, तस्य अस्माभिः लटिरूपाणि तु उक्तानि। इदानीं लिटि वदामः। चकम्भ, चकम्भ, चस्कम्भ, चस्कम्भत्तुः, चस्कम्भुः, चस्कम्भिथ, चस्कम्भत्थुः, चस्कम्भ, चस्कम्भ, चस्कम्भिव, चस्कम्भिम। सम्यक्। ततः लुटि स्कम्ब्धा, स्कम्ब्धारौ, स्कम्ब्धारः, स्कम्ब्धासि, स्कम्ब्धास्थः, स्कम्ब्धास्थ, स्कम्ब्धास्मि, स्कम्ब्धास्वः, स्कम्ब्धास्मः। लृटि स्कम्प्स्यति, स्कम्प्स्यतः, स्कम्प्स्यन्ति, स्कम्प्स्यसि, स्कम्प्स्यथः, स्कम्प्स्यथ, स्कम्प्स्यामि, स्कम्प्स्यावः, स्कम्प्स्यामः। लोटि स्कब्ध्नोतु, श्नोः पक्षे स्कब्ध्नोतु, स्कब्ध्नुतां, स्कब्ध्नुवन्तु, स्कब्ध्नुहि, स्कब्ध्नुतात्, स्कब्ध्नुतं, स्कब्ध्नुता, स्कब्ध्नवानि, स्कब्ध्नवाव, स्कब्ध्नवाम। श्नः पक्षे स्कब्ध्नातु, स्कब्ध्नीतां, स्कब्ध्नन्तु, स्कभान, एवं खलु। हलश्नशानद्धौ इति स्मर्तव्यं। स्कभान, स्कब्ध्नीतात्, स्कब्ध्नीतं, स्कब्ध्नीत, स्कब्ध्नान्, स्कब्ध्नानि, स्कब्ध्नी, स्कब्ध्नवाव, स्कब्ध्नवान, एवं खलु। अग्रे लङि, तत्र स्कब्ध्नीतम् इति अस्ति खलु। स्कब्ध्नवाव, स्कब्ध्नवाम इत्यत्र ईहल्ये घोः इति न स्यात् वा, नाम ईत्वं न स्यात् वा, कुतः न स्यात्? कः अर्थः तत्र इति चेत्, आम्, परन्तु सत्यं सत्यं, नाम तत्र श्नाभ्यस्तयोरात श्नान्तानाम् अङ्गानाम् अभ्यस्तानां च वर्जितानाम् आतः इकारादेशः भवति हलादौ सार्वधातुके इति परतः। परन्तु अत्र अहं चिन्तयामि आडुत्तमस्य पिच्च इत्यनेन आडागमः भवति, अतः तद् ईत्वं न श्रूयते वा इति द्रष्टव्यम् इति चिन्तयामि। अस्तु, उत्तमपुरुषे प्रथमपुरुषे मध्यमपुरुषे तु चिन्ता नास्ति। अस्तु, लङि श्नोः पक्षे अस्कब्ध्नोत्, अस्कब्ध्नुताम्, अस्कब्ध्नुवन्, मध्यमपुरुषे अस्कब्ध्नोः, अस्कब्ध्नुतम्, अस्कब्ध्नुत, अस्कब्ध्नवम्, अस्कब्ध्नुव, अस्कब्ध्नुवम, अस्कब्ध्नुम। श्नः पक्षे अस्कब्ध्नात्, अस्कब्ध्नीताम्, अस्कब्ध्नन्, अस्कब्ध्नाः, अस्कब्ध्नीतम्, अस्कब्ध्नीत, अस्कब्ध्नाम्, अस्कब्ध्नीव, अस्कब्ध्नीम। विधिलिङि श्नोः पक्षे स्कब्ध्नुयात्, स्कब्ध्नुयाताम्, स्कब्ध्नुयुः, स्कब्ध्नुयाः, स्कब्ध्नुयातम्, स्कब्ध्नुयात, स्कब्ध्नुयाम्, स्कब्ध्नुयाव, स्कब्ध्नुयाम। श्नः पक्षे स्कब्ध्नीयात्, स्कब्ध्नीयातां, स्कब्ध्नीयुः, स्कब्ध्नीयाः, स्कब्ध्नीयातं, स्कब्ध्नीयात, स्कब्ध्नीयां, स्कब्ध्नीयाव, स्कब्ध्नीयाम। आशीलिङि स्कभ्यात्, स्कभ्यास्तां, स्कभ्यासुः, स्कभ्याः, स्कभ्यास्तं, स्कभ्यास्त, स्कभ्यासं, स्कभ्यास्व, स्कभ्यास्म। लुङि अस्काम्प्सीत्, अस्काम्ब्धाम्, अस्काम्प्सुः, अस्काम्प्सीः, अस्काम्ब्धम्, अस्काम्ब्ध, अस्काम्प्सम्, अस्काम्प्स्व, अस्काम्प्स्म। लृङि अस्कम्प्स्यत्, अस्कम्प्स्यताम्, अस्कम्प्स्यन्, अस्कम्प्स्यः, अस्कम्प्स्यतम्, अस्कम्प्स्यत, अस्कम्प्स्यम्, अस्कम्प्स्याव, अस्कम्प्स्याम इति च लृङि रूपाणि भवन्ति। तर्हि इमानि स्कम्भु,
स्कन्भु इत्यस्य रूपाणि उक्तानि। इदानीं स्कुन्भु इत्यपि वर्तते खलु, तस्यापि रूपाणि सन्ति। तस्य उक्तानि लोटि च विशेषः दृष्टः, अतः लटि तु उक्तानि आसन्, इदानीं लिटि वदामः। चुस्कुम्भः, चुस्कुम्भतुः, चुस्कुम्भुः, चुस्कुम्भितः, चुस्कुम्भद्धुः, चुस्कुम्भ, चुस्कुम्भ, चुस्कुम्भिव, चुस्कुम्भिम। लृटि नैव लटि उक्तानि खलु, इदानीं लिटि उक्तानि खलु, अतः लिटः अनन्तरं तत्र लुटि कथयामः। स्कुम्भः, स्कुम्भधारौ, स्कुम्भधारः, स्कुम्भधासि, स्कुम्भधास्थः, स्कुम्भधास्थ, स्कुम्भधास्मि, स्कुम्भधास्वः, स्कुम्भधास्मः। लृटि स्कुम्प्स्यति, स्कुम्प्स्यतः, स्कुम्प्स्यन्ति, स्कुम्प्स्यसि, स्कुम्प्स्यथः, स्कुम्प्स्यथ, स्कुम्प्स्यामि, स्कुम्प्स्याव, स्कुम्प्स्यावः, स्कुम्प्स्यामः। लोटि स्कब्नोतु, नाम श्नोः पक्षे, स्कब्नोतु, स्कब्नुतां, स्कब्नुवन्तु, स्कब्नुहि, स्कब्नुतात्, स्कब्नुतं, स्कब्नुत, स्कब्नुवानि, एवं स्कब्नुवानि, स्कब्नुवाव, स्कब्नुवाम। श्नः पक्षे स्कब्नातु, नैव, आम्, स्कब्नातु, स्कुब्नातु, स्कुब्नीतात्, स्कुब्नीतां, स्कुब्नन्तु, एवं खलु। स्कुभान, स्कुब्नीतात्, हलः श्नशानद्धौ इति स्मर्तव्यं। स्कुब्नीतात्, स्कुब्नीतं, स्कुब्नीत, स्कुब्नानि, स्कुब्नाव, स्कुब्नाम, एवं खलु। लङि श्नोः पक्षे अस्कुब्नोत्, अस्कुब्नुता, अस्कुब्नुताम्, अस्कुब्नुवन्, अस्कुब्नोः, अस्कुब्नुतम्, अस्कुब्नुत, अस्कुब्नवम्, अस्कुब्नुव, अस्कुब्नुम। ततः श्नः पक्षे अस्कुब्नात्, अस्कुब्नीताम्, अस्कुब्नन्, अस्कुब्नाः, अस्कुब्नीतम्, अस्कुब्नीत, अस्कुब्नाम्, अस्कुब्नीव, अस्कुब्नीम। विधिलिङि श्नोः पक्षे स्कुब्नुयात्, स्कुब्नुयातां, स्कुब्नुयुः, स्कुब्नुयाः, स्कुब्नुयातं, स्कुब्नुयात, स्कुब्नुयां, स्कुब्नुयाव, स्कुब्नुयाम। श्नः पक्षे स्कुब्नीयात्, स्कुब्नीयातां, स्कुब्नीयुः, स्कुब्नीयाः, स्कुब्नीयातं, स्कुब्नीयात, स्कुब्नीयां, स्कुब्नीयाव, स्कुब्नीयाम। सम्यक्। ततः आशीर्लिङि परस्मैपदे स्कुभ्यात्, स्कुभ्यास्तां, स्कुभ्यासुः, स्कुभ्याः, स्कुभ्यास्तं, स्कुभ्यास्त, स्कुभ्यासं, स्कुभ्यास्व, स्कुभ्यास्म। सम्यक्। लङि परस्मैपदे अस्कौंप्सीत्, अस्कौंब्धाम्, अस्कौंप्सुः, अस्कौंप्सीः, अस्कौंब्धम्, अस्कौंब्ध, अस्कौंप्सम्, अस्कौंप्स्व, अस्कौंप्स्म। लृङि अस्कुंप्स्यत्, अस्कुंप्स्यताम्, अस्कुंप्स्यन्, अस्कुंप्स्यः, अस्कुंप्स्यतम्, अस्कुंप्स्यत, अस्कुंप्स्यम्, अस्कुंप्स्याव, अस्कुंप्स्याम इति इमानि रूपाणि अत्र भवन्ति। अयं महानेव विशेषः कश्चन अत्र अस्माभिः दृष्टः। एवञ्च सौत्राः अपि इमे धातवः तत्र सम्पन्नाः। हलः श्नशानद्धौ इति तु स्मर्तव्यम्, अस्य अपेक्षा अग्रे पुनः पुनः भविष्यति। हलः परस्य श्नः शानद्ध, शानजादेशः हौ परे इति खलु। गां बधान इत्यादयः प्रयोगाः श्रुताः स्युः भवद्भिः, तत्र एषा एव व्यवस्था अस्ति। अस्तु, अग्रे पठिष्यते इतोपि विस्तरेण। सद्यः अग्रे गच्छामः, अग्रिमं धातुम् अधुना गृह्णीमः, तस्य रूपाणि पठामः। व्याख्यातापि किमपि कथयन्नस्ति, तदपि पश्यामः। किं कथयति? स्तभ्नेति, स्तभानेति कथयति। श्नाप्रत्ययस्य शानजादेशे कृते
अतो हे हे इति लुक् एवं खलु यथा भव इत्यादिषु लुक् भवति खलु तद्वत् प्रकृतेपि केन अतो हे लुक् भवति इति बहवः यथा भव पठ गच्छ इत्यादिषु तद्वत् प्रकृतेपि यतस्तवः न इति भवति इति भावः समीचीनं तदेव अधुना अस्माभिः अग्रिमं धातुमादाय विमर्शः कर्तव्यः इत्युक्तमेव खलु अतः अग्रे धातुः भवति एवं युञ् बन्धने इति भवति अग्रिमः धातुः बन्धनार्थकः तस्य युनाति युनीते योता इति त्रीणि रूपाणि मूले दृश्यन्ते अस्य अन्यानि सर्वाणि रूपाणि वयं कथयामः उभयपदी भवति यतोहि ङित् अस्ति आम् युनाति युनीतः युनन्ति युनासि युनीथः युनीथ युनामि युनीवः युनीमः इति लटि आत्मनेपदे युनीते युनाते यूनते युनीषे युनाथे युनीध्वे युने युनीवहे युनीमहे सम्यक् ततः लिट्लकारे परस्मैपदे युयाव युयुवतुः युयुवुः युयोथ युयुविथ युयुवथुः युयुव युयाव युयुव युयुविव युयुविम आत्मनेपदपक्षे युयते युयवाते युयविरे युयुविषे युयुवाथे युयुविद्वे युयुविद्वे युयुवे युयुविवहे युयुविमहे ततः तत्र लुटि योता योतारौ योतारः योतासि योतास्थः योतास्थ योतास्मि योतास्वः योतास्मः इति परस्मैपदपक्षे योता योतारौ योतारः योतासि योतासे योतासाथे योताद्भे योताहे योतास्वहे योतास्महे इति आत्मनेपदपक्षे लृटि परस्मैपदे योष्यति योष्यतः योष्यन्ति योष्यसि योष्यथः योष्यथ योष्यामि योष्यावः योष्यामः आत्मनेपदपक्षे योष्यते योष्येते योष्यन्ते योष्यसे योष्येथे योष्यद्वे योष्ये योष्यावहे योष्यामहे लोटि परस्मैपदे युनातु युनीतात् युनीतां युनन्तु युनीः युनीतात् युनीतं युनीत युनानि युनाव युनाम आत्मनेपदपक्षे युनीतां युनातां युनतां युनीष्व युनाथां युनीध्वं युनै युनावहै युनामहै ततः लङि परस्मैपदपक्षे अयुनात् अयुनीताम् अयुनन् अयुनाः अयुनीतम् अयुनीत अयुनाम् अयुनीव अयुनीम लङि आत्मनेपदे अयुनीत् अयुनाताम् अयुनत अयुनीथाः अयुनाथाम् अयुनीध्वम् अयुनि अयुनीवहि अयुनीमहि परस्मैपदपक्षे विधिलिङि युनीयात् युनीयातां युनीयुः युनीयाः युनीयातं युनीयात युनीयां युनीयाव युनीयाम आत्मनेपदपक्षे युनीत युनीयातां युनीरन् युनीथाः युनीयाथां युनीध्वं युनीय युनीवहि युनीमहि विधिलिङि परस्मैपदपक्षे यूयात् यूयास्तां यूयासुः यूयाः यूयास्तं यूयास्त यूयासं यूयास्व यूयास्म आत्मनेपदपक्षे योषिष्ठा योषियास्तां योषिरन् योषिष्ठाः योषियास्थां योषिध्वं योषीय योषीवहि योषीमहि ततः लुङि परस्मैपदपक्षे अयौषीत् अयौष्टाम् अयौषुः अयौषीः अयौष्टम् अयौष्ट अयौषम् अयौष्व अयौष्म आत्मनेपदपक्षे अयोष्ट अयोषाताम् अयोषत अयोष्ठाः अयोषाथाम् अयोढ्वम्
अयोषि अयोष्वहि अयोष्महि। परस्मैपदपक्षे अयोष्यत् अयोष्ये अयोष्यतां लृङि लृङ् लकारे परस्मैपदे अयोष्यत् अयोष्यताम् अयोष्यन् अयोष्यः अयोष्यतम् अयोष्यत अयोष्यम् अयोष्याव अयोष्याम। आत्मनेपदपक्षे अयोष्यता अयोष्येताम् अयोष्यन्त अयोष्यथाः अयोष्येथाम् अयोष्यध्वम् अयोष्ये अयोष्यावहि अयोष्यामहि इति इमानि रूपाणि भवन्ति। बन्धनार्थकः अयं धातुः पठितः अस्तु। तत्र क्नूञ् शब्दे इति अस्ति अग्रिमः धातुः। मूले क्नूताति क्नूनाति क्नूनीते क्नविता सेडेव भवति इति कृत्वा लोटः अपि एकं रूपं दत्तम् अस्तु। लटि वदामः परस्मैपदे। अयम् अकर्मकः भवति धातुः अस्तु। क्नूनाति क्नूनीतः क्नूनन्ति क्नूनासि क्नूनीथः क्नूनीथः क्नूनामि क्नूनीवः क्नूनीमः। आत्मनेपदपक्षे क्नूनीते क्नूनाते क्नूनते क्नूनीषे क्नूनाथे क्नूनीध्वे क्नूने क्नूनीवहे क्नूनीमहे। ततः परस्मैपदपक्षे लिटि चुक्नाव चुक्नुवतुः चुक्नुवुः चुक्नुविथ चुक्नुवथुः चुक्नुव चुक्नाव चुक्नव चुक्नुविव चुक्नुविम। एवं खलु। ततः लिटि एव आत्मनेपदपक्षे चुक्नुवे चुक्नुवाते चुक्नुविरे चुक्नुविषे चुक्नुवाते चुक्नुविड्वे चुक्नुविद्वे चुक्नुवे चुक्नुविवहे चुक्नुविमहे। परस्मैपदपक्षे लुटि क्नमिता क्नमितारो क्नमितारः क्नमितासि क्नमितास्थः क्नमितास्थ क्नमितास्मि क्नमितास्वः क्नमितास्मः। आत्मनेपदपक्षे क्नमिता क्नमितारो क्नमितारः क्नमितासे क्नमितासाथे क्नमिताध्वे क्नमिताहे क्नमितास्वहे क्नमितास्महे। लृटि परस्मैपदपक्षे क्नमिष्यति क्नमिष्यतः क्नमिष्यन्ति क्नमिष्यसि क्नमिष्यथः क्नमिष्यथ क्नमिष्यामि क्नमिष्यावः क्नमिष्यामः। आत्मनेपदपक्षे क्नमिष्यते क्नमिष्येते क्नमिष्यन्ते क्नमिष्यसे क्नमिष्येथे क्नमिष्यध्वे क्नमिष्ये क्नमिष्यावहे क्नमिष्यामहे। लोटि परस्मैपदपक्षे क्नूनातु क्नूनीतात् क्नूनीतां क्नूनन्तु क्नूनीः क्नूनीतात् क्नूनीतं क्नूनीत क्नूनानि क्नूनाव क्नूनाम। आत्मनेपदपक्षे लोटि क्नूनीतां क्नूनातां क्नूनतां क्नूनीष्व क्नूनाथां क्नूनीध्वं क्नूनै क्नूनावहै क्नूनामहै। लङि परस्मैपदपक्षे अक्नूतात् अक्नूतात् अक्नूनीताम् अक्नूनन् अक्नूनाः अक्नूनीतम् अक्नूनीत अक्नूनाम् अक्नूनीव अक्नूनीम। आत्मनेपदपक्षे लङि अक्नूनीत अक्नूनाताम् अक्नूनत अक्नूनीथाः अक्नूनाथाम् अक्नूनीध्वम् अक्नूनि अक्नूनीवहि अक्नूनीमहि। विधिलिङि परस्मैपदपक्षे क्नूनीयाता क्नूनीयात् क्नूनीयातां क्नूनीयुः क्नूनीयाः क्नूनीयातं क्नूनीयात क्नूनीयां क्नूनीयाव क्नूनीयाम। आत्मनेपदपक्षे क्नूनीत क्नूनीयातां क्नूनीरन् क्नूनीथाः क्नूनीयाथां क्नूनीध्वं क्नूनीया क्नूनीवहि क्नूनीमहि। आशीर्लिङि परस्मैपदपक्षे क्नूयात् क्नूयातां क्नूयासुः नैव क्नूयात् क्नूयास्तां क्नूयासुः क्नूयाः क्नूयास्तं क्नूयास्त क्नूयासं क्नूयास्व क्नूयास्म। आत्मनेपदपक्षे क्नविशीष्ट क्नविषीयास्तां क्नविषीरन् क्नविशीष्ठाः क्नविषीयास्थां क्नविषीध्वं क्नविषीध्वं क्नविषीय क्नविषीवहि क्नविषीमहि। लुङि परस्मैपदपक्षे
अक्नावीत अक्नाविष्टाम् अक्नाविषुः अक्नावीः अक्नाविष्टम् अक्नाविष्ट अक्नाविषम् अक्नाविश्व अक्नाविष्म। आत्मनेपदपक्षे अक्नविष्ट अक्नविषाताम् अक्नविषत अक्नविष्ठाः अक्नविषाथाम् अक्नविध्वम् अक्नविध्वम् अक्नविषि अक्नविश्वहि अक्नविष्महि। लृङि परस्मैपदपक्षे अक्नविष्यत् अक्नविष्यताम् अक्नविष्यन् अक्नविष्यः अक्नविष्यतम् अक्नविष्यत अक्नविष्यम् अक्नविष्याव अक्नविष्याम। लृङि आत्मनेपदपक्षे अक्नविष्यत अक्नविष्येताम् अक्नविष्यन्त अक्नविष्यथाः अक्नविष्येथाम् अक्नविष्यध्वम् अक्नविष्ये अक्नविष्यावहि अक्नविष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनम्। अग्रे धातुः भवति द्रूण्यहिंसायां सकर्मकः। द्रूणाति द्रूणीते इति रूपद्वयम् उक्तं वर्तते। मूले अन्यानि रूपाणि वयं वदामः। तत्र लटि परस्मैपदे द्रूणाति द्रूणीतः द्रूणन्ति द्रूणासि द्रूणीथः द्रूणीथः द्रूणामि द्रूणीवः द्रूणीमः। आत्मनेपदपक्षे द्रूणीते द्रूणाते द्रूणते द्रूणीषे द्रूणाथे द्रूणीध्वे द्रूणे द्रूणीवहे द्रूणीमहे। परस्मैपदपक्षे लिटि दुद्राव दुद्रुवतुः दुद्रुवुः दुद्रविथ दुद्रुवथुः दुद्रुव दुद्राव दुद्रव दुद्रुविव दुद्रुविम। आत्मनेपदपक्षे दुद्रुवे दुद्रुवाते दुद्रुविरे दुद्रुविषे दुद्रुवाथे दुद्रुविड्भे दुद्रुविध्वे दुद्रुवे दुद्रुविवहे दुद्रुविमहे। लुटि परस्मैपदे द्रविता द्रवितारौ द्रवितारः द्रवितासि द्रवितास्थः द्रवितास्थ द्रवितास्मि द्रवितास्वः द्रवितास्मः। आत्मनेपदपक्षे द्रविता द्रवितारौ द्रवितारः द्रवितासे द्रवितासाथे द्रविताध्वे द्रविताहे द्रवितास्वहे द्रवितास्महे। लृटि परस्मैपदे द्रविष्यति द्रविष्यतः द्रविष्यन्ति द्रविष्यसि द्रविष्यथः द्रविष्यथः द्रविष्यामि द्रविष्यावः द्रविष्यामः। आत्मनेपदे द्रविष्यते द्रविष्येते द्रविष्यन्ते द्रविष्यसे द्रविष्येथे द्रविष्यध्वे द्रविष्ये द्रविष्यावहे द्रविष्यामहे। लोटि परस्मैपदे द्रूणीता द्रूणातु द्रूणीता क्षन्तव्यः द्रूणातु द्रूणीता द्रूणीतां द्रूणन्तु द्रूणीः द्रूणीता द्रूणीतं द्रूणीता द्रूणानि द्रूणाव द्रूणाम। आत्मनेपदपक्षे द्रूणीतां द्रूणातां द्रूणतां द्रूणीष्व द्रूणाथां द्रूणीध्वं द्रूणै द्रूणावहै द्रूणामहै। लङि परस्मैपदपक्षे अद्रूणात् अद्रूणीताम् अद्रूणन् अद्रूणाः अद्रूणीतम् अद्रूणीत अद्रूणाम् अद्रूणीव अद्रूणीम। आत्मनेपदपक्षे अद्रूणीत अद्रूणाताम् अद्रूणत अद्रूणीथाः अद्रूणाथाम् अद्रूणीध्वम् अद्रूणी अद्रूणीवहि अद्रूणीमहि। ततः परस्मैपदपक्षे विधिलिङि द्रोणीया द्रोणीयातां द्रोणीयुः द्रोणीयाः द्रोणीयातं द्रोणीयात द्रोणीयाम द्रोणीयां द्रोणीयाव द्रोणीयाम। आत्मनेपदपक्षे द्रोणीत द्रोणीयातां द्रोणीरन् द्रोणीथाः द्रोणीयाथां द्रोणीध्वं द्रोणीया द्रोणीवहि द्रोणीमहि। आशीर्लिङि परस्मैपदपक्षे द्रूया द्रूयास्तां द्रूयासुः द्रूयाः द्रूयास्तं द्रूयास्त द्रूयासं द्रूयास्व द्रूयास्म। आत्मनेपदपक्षे द्रविशीष्ट द्रविशीयास्तां द्रविशीरन् द्रविशीष्ठाः द्रविशीयास्तां द्रविशीष्ठं द्रविशीय द्रविशीवहि द्रविशीमहि। लुङि परस्मैपदपक्षे अद्रावीत् अद्राविष्टाम् अद्राविषुः अद्रावीः अद्राविष्टम् अद्राविष्ट अद्राविषम् अद्राविश्व अद्राविष्म। आत्मनेपदपक्षे लुङि अद्राविष्ट अद्राविषाताम् अद्राविषत अद्राविष्ठाः अद्राविषाथाम् अद्राविड्ढम् अद्राविध्वम् अद्राविषि अद्राविश्वहि अद्राविष्महि। लृङि परस्मैपदपक्षे अद्रविष्यत् अद्रविष्यताम् अद्रविष्यन् अद्रविष्यः अद्रविष्यतम् अद्रविष्यत अद्रविष्यम् अद्रविष्याव अद्रविष्याम।
आत्मनेपदपक्षे अद्रविष्यत, अद्रविष्येताम्, अद्रविष्यन्त, अद्रविष्यथाः, अद्रविष्येथाम्, अद्रविष्यध्वम्, अद्रविष्ये, अद्रविष्यावहि, अद्रविष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे धातुः भवति पुण्यपवने इति। तत्र आरम्भे एव कश्चन विशेषः उच्यमानः वर्तते। व्याख्यातापि तत्र कथयति प्वादीनां ह्रस्वः। तत्र पू आदिः येषां ते प्वादयः, एवं किल? तेषां प्वादीनां षष्ठ्यन्तं पदं भवति ह्रस्वः इति प्रथमान्तं। व्याख्याता कथयति ष्ठिवुक्लमुचमां, समग्रं सूत्रं कथं? ष्ठिवुक्लमुचमां शिति इत्यतः शितीत्यनुवर्तते इत्यभिप्रेत्य शेषं पूरयति शितिपरे इति मूले पश्यन्तु। नाम शितिपरे प्वादिनां ह्रस्वः, प्वादयः ये धातवः सन्ति तेषां शितिपरे ह्रस्वो भवति इति तत्र उच्यते। शित् च सार्वधातुलकारविषय एवं खलु। अतः सार्वधातुकलकारे परतः एव अयं ह्रस्वः अस्माभिः स्मर्तव्यः। पुनाति, अन्यथा पूनाति इति भवति स्म, एवं खलु। अस्तु। पुनाति, पुनीतः, पुनन्ति, पुनासि, पुनीथः, पुनीथः, पुनामि, पुनीवः, पुनीमः। लटि पर आत्मनेपदे मूले एकं रूपं दत्तमस्ति पुनीते, पुनीते, पुनाते, पुनते, पुनीषे, पुनाथे, पुनीध्वे, पुने, पुनीवहे, पुनीमहे। लिटि पुपाव, पुपुवतुः, पुपुवुः, पुपविथ, पुपुवथुः, पुपुव, पुपाव, पुपव, पुपविव, पुपविम। सम्यक्। आत्मनेपदपक्षे पुपुवे, पुपुवाते, पुपुविरे, पुपुविषे, पुपुवाथे, पुपुविध्वे, पुपुविड्ध्वे, पुपुवे, पुपुविवहे, पुपुविमहे। लुटि परस्मैपदे लुटि मूले एकं रूपं दत्तमस्ति पविता। व्याख्याता कथयति ऊकारान्तत्वात् सेड् इति भावः, एवं खलु। तदेव ऊदृदन्ते इत्यादि नियममपि अत्र स्मरामः चेत् स्पष्टता भवति। अस्तु। आं तर्हि पविता, पवितारो, पवितारः, पवितासि, पवितास्थः, पवितास्थः, पवितास्मि, पवितास्वः, पवितास्मः। आत्मनेपदपक्षे पविता, पवितारो, पवितारः, पवितासे, पवितासाथे, पविताध्वे, पविताहे, पवितास्वहे, पवितास्महे। लृटि परस्मैपदे भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यथः, भविष्यथः, भविष्यामि, भविष्यावः, भविष्यामः। आत्मनेपदपक्षे भविष्यते, भविष्येते, भविष्यन्ते, भविष्यसे, भविष्येथे, भविष्यद्वे, भविष्ये, भविष्यावहे, भविष्यामहे। लोटि पुनातु, पुनीतात्, पुनीतं, पुनीतां, पुनन्तु, पुनीः, पुनीतात्, पुनीतं, पुनीता, पुनानि, पुनाव, पुनः। आत्मनेपदपक्षे पुनीतां, पुनातां, पुनतां, पुनीष्व, पुनाथां, पुनीध्वं, पुनै, पुनावहै, पुनामहै। लङि आत्मनेपदपक्षे अपुनात्, अपुनीताम्, अपुनन्, अपुनाः, अपुनीतम्, अपुनीता, अपुनाम्, अपुनीव, अपुनीम। आत्मनेपदपक्षे अपुनीत, अपुनाताम्, अपुनता, अपुनीथाः, अपुनाथाम्, अपुनीध्वम्, अपुनि, अपुनीवहि, अपुनीमहि। विधिनिः परस्मैपदपक्षे पुनीयात्, पुनीयातां, पुनीयुः, पुनीयाः, पुनीयातं, पुनीयात, पुनीयां, पुनीयाव, पुनीयाम। आत्मनेपदपक्षे पुनीत, पुनीयातां, पुनीरन्, पुनीथाः, पुनीयाथां, पुनीध्वं, पुनीय, पुनीवहि, पुनीमहि। आशीर्लिङ्गि परस्मैपदपक्षे पूयात्, पूयास्तां, पूयासुः, पूयाः, पूयास्तं, पूयास्त, पूयासं, पूयास्व, पूयास्म।
आत्मनेपदपक्षे पविशिष्टपविशीयास्तां पविशीरन् पविशिष्ठाः पविशीयास्तां पविशीध्वं पविशीध्वं पविशीय पविशीवहि पविशीमहि। लुङि अपावीत् अपाविष्टाम् अपाविशुः अपावीः अपाविष्टम् अपाविष्टा अपाविशम् अपाविश्व अपाविष्म। आत्मनेपदपक्षे अपविष्ट अपविषाताम् अपविषतः अपविष्टाः अपविषाताम् अपविड्वम् अपविद्वम् अपविषि अपविश्वहि अपविष्महि। लृङि परस्मैपदपक्षे अपविष्यत् अपविष्यताम् अपविष्यन् अपविष्यः अपविष्यतम् अपविष्यत अपविष्यम् अपविश्याव अपविश्याम। आत्मनेपदपक्षे अपविष्यत अपविष्येताम् अपविष्यन्त अपविष्यथाः अपविष्येताम् अपविष्यध्वम् अपविश्ये अपविश्यावहि अपविश्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे धातुः दृश्यते लूञ्छेदने लुणाति लुणीते इति रूपद्वयमस्ति। लटि परस्मैपदे लुणाति लुणीतः लुणन्ति क्वादिनां ह्रस्वः इति स्मर्तव्यं। लुनासि लुनीथः लुनीथः लुनामि लुनीवः लुनीमः शितिपरतः इत्युक्तं खलु, अतः तत् स्मर्तव्यम् क्वादिनां ह्रस्वः इत्यनेन। अस्तु। आत्मनेपदपक्षे लुनीते लुनाते लूनते लुनीषे लुनाथे लुनीध्वे लुणे लुनीवहे लुनीमहे। लिटि परस्मैपदपक्षे लुलाव लुलुवतुः लुलुवुः लुलुविथ लुलुवथुः लुलुव लुलाव लुलव लुलुविव लुलुविम। आत्मनेपदपक्षे लुलुवे लुलुवाते लुलुविरे लुलुविषे लुलुवाथे लुलुविद्वे लुलुविड्वे लुलुवे लुलुविवहे लुलुविमहे। लुटि परस्मैपदे लविता लवितारौ लवितारः लवितासि लवितास्थः लवितास्थ लवितास्मि लवितास्वः लवितास्मः। आत्मनेपदपक्षे लविता लवितारौ लवितारः लवितासे लवितासाथे लविताद्वे लविताहे लवितास्वहे लवितास्महे। लृटि परस्मैपदपक्षे लविष्यति लविष्यतः लविष्यन्ति लविष्यसि लविष्यत्थः लविष्यथः लविष्यामि लविष्यावः लविष्यामः। आत्मनेपदपक्षे लविष्यते लविष्येते लविष्यन्ते लविष्यसे लविष्येथे लविष्यध्वे लविष्ये लविष्यावहे लविष्यामहे। लोटि परस्मैपदे लुनातु लुनीतात् लुनीतां लुनन्तु लुनीः लुनीतात् लुनीतं लुनीत लुनानि लुनाव लुनाम। आत्मनेपदपक्षे लुनीतां लुनातां लूनत लुनतां लुनीष्व लुनाथां लुनीध्वं लुनै लुनावहै लुनामहै। लङि परस्मैपदपक्षे अलुनात् अलुनीताम् अलुनन् अलुनाः अलुनीतम् अलुनीत अलुनाम् अलुनीव अलुनीम। आत्मनेपदपक्षे अलुनीत अलुनाताम् अलुनत अलुनीथाः अलुनाथाम् अलुनीध्वम् अलुनि अलुनीवहि अलुनीमहि। विधिलिङि परस्मैपदपक्षे लुनीयात् लुनीयातां लुनीयुः लुनीयाः लुनीयातं लुनीयात लुनीयां लुनीयाव लुनीयाम। आत्मनेपदपक्षे लुनीत लुनीयातां लुनीरन् लुनीथाः लुनीयाथां लुनीध्वं लुनीय लुनीवहि लुनीमहि। आशीलिङि परस्मैपदपक्षे लूयात् लूयास्तां लूयासुः लूयाः लूयास्तं लूयास्त लूयासं लूयास्व लूयास्म। आत्मनेपदपक्षे लविशीष्ट लविशीयास्तां लविशीरन् लविशीष्ठाः लविशीयास्थां लविशीध्वं लविशीध्वं लविशीय लविशीवहि लविशीमहि। लुङि परस्मैपदपक्षे अलावीत् अलाविष्टाम् अलाविशुः अलावीः अलाविष्टम् अलाविष्टा अलाविषम् अलाविश्व अलाविष्म। आत्मनेपदपक्षे अलविष्ट अलविषाताम् अलविषत अलविष्ठाः अलाविषाथाम् अलविड्वम् अलविध्वम् अलविषि अलविश्वहि अलविष्महि। लृङि परस्मैपदपक्षे अलविष्यत् अलविष्यताम् अलविष्यन् अलविष्यः अलविष्यतम् अलविष्यत अलविष्यम् अलविष्याव अलविष्याम। आत्मनेपदपक्षे अलविष्यत अलविष्येताम् अलविष्यन्त अलविष्यथाः अलविष्येताम् अलविष्यध्वम् अलविष्ये अलविष्यावहि अलविष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनम्। ततः अग्रे धातुः भवति स्त्रूञ आच्छादने। व्याख्याता कथयति सेट् स्तृणाति स्तृणीते
इति रूपद्वयं दत्तमस्ति। लटि परस्मैपदे स्तृणाति अणत्वं भविष्यति। स्तृणाति स्तृणीतः स्तृणन्ति, स्तृणासि स्तृणीतः स्तृणीतः, स्तृणामि स्तृणीवः स्तृणीमः। वादिनां ह्रस्वः अपि द्रष्टव्यः। आत्मनेपदपक्षे स्तृणीते स्तृणाते स्तृणते, स्तृणीषे स्तृणाथे, स्तृणीध्वे, स्तृणे स्तृणीवहे स्तृणीमहे। लिटि मूले तस्तार तस्तरतुः इति रूपद्वयं दृश्यते। व्याख्याता कथयति तस्तरतुः इति कित्वेपि रुच्यतृताम् इति गुणः, एवं खलु। अस्तु, परस्मैपदपक्षे तस्तार तस्तरतुः तस्तरुः तस्तरिथ तस्तरथुः तस्तरा, तस्तार तस्तर तस्तरिव तस्तरिमा। आत्मनेपदपक्षे तस्तरे तस्तराते तस्तरिरे, तस्तरिषे तस्तराथे तस्तरिढ्ढे तस्तरिध्वे, तस्तरे तस्तरिवहे तस्तरिमहे। ततः परस्मैपदपक्षे लुटि मूले रूपं दत्तमस्ति स्तरिता स्तरीता। स्मर्यते किल, किं कः विशेषः, वृतो वा इति दीर्घविकल्पः इति कथयति व्याख्याता। अस्तु, आदौ इटः ह्रस्वपक्षे रूपाणि परस्मैपदे कथयामः। एवम्, अस्तु, आदौ दीर्घपक्षे कथयामः। स्तरीता स्तरीतारौ स्तरीतारः, स्तरीतासि स्तरीतास्थः, स्तरीतास्थः, स्तरीतास्मि स्तरीतास्वः, स्तरीतास्मः। ततः इटः ह्रस्वपक्षे स्तरिता स्तरितारौ स्तरितारः, स्तरितासि स्तरितास्थः, स्तरितास्थः, स्तरितास्मि स्तरितास्वः, स्तरितास्मः। इदानीं लुटि आत्मनेपदे इटः दीर्घपक्षे कथयामः। स्तरीता स्तरीतारौ स्तरीतारः, स्तरीतासे स्तरीतासाथे, स्तरीताध्वे स्तरीताहे, स्तरीतास्वहे, स्तरीतास्महे। इटः पक्षे कथयामः। स्तरिता स्तरितारौ स्तरितारः, स्तरितासे स्तरितासाथे, स्तरिताध्वे स्तरिताहे, स्तरितास्वहे, स्तरितास्महे। ततः लृट् लकारः अग्रे भवति। तस्य परस्मैपदे ईटः पक्षे, नाम इटः दीर्घपक्षे स्तरीष्यति स्तरीष्यतः स्तरीष्यन्ति, स्तरीष्यसि स्तरीष्यथः स्तरीष्यथ, स्तरीष्यामि स्तरीष्यावः स्तरीष्यामः। इटः ह्रस्वपक्षे एव स्तरिष्यति स्तरिष्यतः स्तरिष्यन्ति, स्तरिष्यसि स्तरिष्यथः स्तरिष्यथ, स्तरिष्यामि स्तरिष्यावः स्तरिष्यामः। आत्मनेपदपक्षे इटः दीर्घपक्षे स्तरीष्यते स्तरीष्येते स्तरीष्यन्ते, स्तरीष्यसे स्तरीष्येथे स्तरीष्यध्वे, स्तरीष्ये स्तरीष्यावहे स्तरीष्यामहे। ह्रस्वपक्षे स्तरिष्यते स्तरिष्येते स्तरिष्यन्ते, स्तरिष्यसे स्तरिष्येथे स्तरिष्यध्वे, स्तरिष्ये स्तरिष्यावहे स्तरिष्यामहे। समीचीनम्। अधुना अग्रे लोट् लकारः भवति। तस्य परस्मैपदपक्षे स्तृणातु स्तृणीतात् स्तृणतां स्तृणन्तु, स्तृणीः स्तृणीतात् स्तृणीतं स्तृणीतं स्तृणीत, स्तृणानि स्तृणाव स्तृणाम। आत्मनेपदपक्षे स्तृणीतां स्तृणीतां स्तृणातां स्तृणतां, स्तरणीष्व स्तरणाथां स्तरणीध्वं, स्तरणै स्तरणावहै स्तरणामहै। परस्मैपदपक्षे अस्तृणात् अस्तृणीताम् अस्तृणन्, अस्तृणाः अस्तृणीतम् अस्तृणीत, अस्तृणाम् अस्तृणीव अस्तृणीम। आत्मनेपदपक्षे अस्तृणीत् अस्तृणाताम् अस्तृणत, अस्तृणीथाः अस्तृणाथाम् अस्तृणीध्वम्, अस्तृणी अस्तृणीवहि अस्तृणीमहि। विधिनी परस्मैपदपक्षे स्त्रीणीयात् स्त्रीणीयातां स्त्रीणीयुः, स्त्रीणीयाः स्त्रीणीयातं स्त्रीणीयात, स्त्रीणीयां स्त्रीणीयाव स्त्रीणीयाम। आत्मनेपदपक्षे स्त्रीणीत स्त्रीणीयातां स्त्रीणीरन्, स्त्रीणीथाः स्त्रीणीयाथां स्त्रीणीध्वं, स्त्रीणीय स्त्रीणीवहि स्त्रीणीमहि। आशीर्लिङ्गि परस्मैपदपक्षे तत्र कश्चन विशेषः
उच्यमानः वर्तते व्याख्यायां मूले अपि। तद् वस्तुतः विधिलिङ्गे एव सः विशेषः उच्यमानः अस्ति। अस्तु, एतं विशेषं पुरस्कृत्य वयम् अग्रिमे पाठे इतः आरभ्य पठिष्यामः। नाम स्त्री इत्यस्य विधिलिङ्गः आरभ्य। नैव, आशीर्लिङ्गे एव विशेषः अस्ति। अस्तु अस्तु, तर्हि विधिलिङ्गः स्त्रीणीयात् इत्यादीनि रूपाणि उक्तानि खलु। आत्मनेपदपक्षे स्त्रीणीत इति रूपं मूले दत्तमस्ति। स्त्रीणीत, स्त्रीणीयातां, स्त्रीणीरन्, स्त्रीणीधाः, स्त्रीणीयाथां, स्त्रीणीध्वं, स्त्रीणीय, स्त्रीणीवहि, स्त्रीणीमहि। आशीर्लिङ्गः आरभ्य अग्रिमे पाठे वयं पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिः हृदिवं तोष्टूयमानोऽप्यवणो विगुरुविजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च क्रियादिप्रकरणस्यास्य अस्माकं क्रमे एषः द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।